अथ प्रथमोऽध्यायः। हरिः ॐ। गणानां त्वा गणपतिं हवामहे, प्रियाणां त्वा प्रियपतिं हवामहे, निधीनां त्वा निधिपतिं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह, बृहत्कृष्णिहाककुत्सूचिभिः शम्यन्तु त्वा। द्विपदाजाश्च तुक्पदास्त्रिपदाजाश्च खट्पदाः, द्विछन्दाजाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा। सहस्तोमाः सह छन्दस आवृताः, सह प्रमा रेखयाः सप्तदेव्याः। पूर्वेखां पन्थामनुदृश्य धीरा, अन्वालेभिरेरथ्यो न रश्मिन्। जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति। दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः। शिवसङ्कल्पमस्तु जेन कर्माण्यपशो मनीखिनो जग्ने कृण्वन्ति विदथे कुधीराः। जदपूर्वं जक्षमन्ताः प्रजानां तन्मे मनः। शिवसङ्कल्पमस्तु जत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः। शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं। जेन जग्नस्तायते सप्तहोता तन्मे मनः। शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामरजुगुंखि, यस्मिन् प्रतिष्ठिता रतना वाविवाराः। यस्मिंश्चित्तगुं सर्वमोदं प्रजानां तन्मे मनः। शिवसङ्कल्पमस्तु सुधारधिरस्वानिव जन्मनुख्यान्ने नीयतेभिषुभिर्वाजिन इव। हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः। शिवसङ्कल्पमस्तु। हरिः ॐ। इति प्रथमोऽध्यायः। श्रीशाम्ब सदाशिवार्पणमस्तु। अथ प्रथमोऽध्यायः। हरिः ॐ। गणानां त्वा गणपतिं हवामहे, प्रियाणां त्वा प्रियपतिं हवामहे, निधीनां त्वा निधिपतिं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्। गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह, बृहत्कृष्णिहाककुत्सूचिभिः शम्यन्तु त्वा। द्विपदाजाश्च तुक्पदास्त्रिपदाजाश्च खट्पदाः, द्विछन्दाजाश्च सच्छन्दाः
छन्दाः सूचीभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृताः सह प्रमा रेखयाः सप्तदेव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वालेभिरेरथ्यो न रश्मिन्न जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपशो मनीखिणो जग्ने कृण्वन्ति विदथे कुधीराः जदपूर्वं जक्षमन्ताः प्रजानन्तन्मे मनः शिवसङ्कल्पमस्तु जत्प्रज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं जेन जग्नस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचः सामरजुगुंखि जस्मिन् प्रतिष्ठिता रतना वाविवाराः तस्मिंश्चित्तगो सर्वमोतं प्रजानन्तन्मे मनः शिवसङ्कल्पमस्तु सुभारतिरस्वानिव जन्मनुख्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ इति प्रथमोऽध्यायः। श्रीशाम्ब सदाशिवार्पणमस्तु। मारी मेलडी आरे मारी मेलडी सारा रे परतापे जिंदगी चाले से रे मारी जोर और राख मेलडी जोड़े मारी मेलडी जय जय नाना वागुड़ वाली मेलडी ए राख जे मेलडी कायम हारे हारू मेलडी कायम हारे हारू तारा सिवाय कोई नथी मारू जगता मेलडी नाम हम भारू तारा सिवाय जग मां कोई न मारू बेली आवजे तू तो वेली तारा सिवाय कोई ने ना हम बारू मारी मेलडी
મેલડી બીજું શું માંગુ માંગુ એ પેલા મારી મેલડી રે આલતી કોઈ વાતે ખોટ મારી મેલડી ના રાખતી ઓ તારા વિના માડી મારું જીવન નકામું તારા ચોપડે રાખજે માડી મારું પાનું એ રાખજે મેલડી ધ્યાન તું અમારું તારા સિવાય કોઈ ના રે મારું ઘરનું ગાડું હાલે તારા નામથી રાજી સે બાંધવા મેલડી તારા કામથી ઓ મારી મેલડી મારી આ દુનિયાનો તું છે રે ભગવાન જો કર્યા એમ કરજે બાંધવાના કામ જો મેલડી કુળનું રે અજવાળું મારી મેલડી તું કરજે હારે હારું હા તારા સિવાય જગમાં કોઈ ના મારું હા મારી મેલડી માવતર તું રાખવાડી માડી લીલો મારો નેહડો અરે અભિલ ગુલાલ કંકુડા સંતાવું માર્ગનો માડી ફૂલડા વેરાવું હે વેરાવા દાવે માતાને બોલાવું દાખલિયા તેડાવી ચૂડા દોરાવું એ મેલડી હાથ લે
સિંહની મેલડી ઉતારો હે તે આરતી ઓ માં બોલવડાની મેલડી ઉતારો હે તે આરતી સિંહની મેલડી ઉતારો હે તે આરતી બોલવડાની મેલડી ઉતારો હે તે આરતી મહામાયા મેલડી ઉતારો હે તે આરતી મહેન્દ્ર સિંહની મેલડી ઉતારો હે તે આરતી મહામાયા મેલડી ઉતારો હે તે આરતી બોલવડાની મેલડી ઉતારો હે તે આરતી अथ द्वितीयोऽध्यायः हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठद्दशाङ्गुलम्
पुरुख एवेदग्गु सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुखः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येहाभवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूताः संवृतं प्रखदाज्यम् पशुंस्तांश्चक्रे वायव्यानारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतरेचाः सामानि जगनीरे छन्दागुंसि जगनीरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचोभयादताः गावो जगनीरे तस्माज्जाता अजावयाः तञ्जगनं बर्हि प्रोक्षन् पुरुखं जातमग्रताः तेन देवा अयजन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधुः पतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः क्रेताः पूरू तदस्य जद्वैश्याः पद्भ्यागुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशाः श्रोत्रात् तथा लोकान् अकल्पयन् जत्पुरुखेण हविखादेवा जग्नमतन्वत वसन्तोऽस्यासीदाज्यङ्घ्रिक्म इदमाः शरद्दविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधाः क्रेताः देवा जद्यग्नन्तन्वाना अबध्नन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्तजतरपूर्वे साध्याः सन्ति देवाः पद्भ्याः संवृताः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधधूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमसाः परस्तात्
तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहिताः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातम् कृष्णन्निखाणामुम् इखाण सर्वलोकम् इखाण हरिः ॐ इति द्वितीयोऽध्यायः। श्री सांब सदाशिवार्पणमस्तु। मेलडी माना ए मारी मेलडी माना नोमनी महामाया नोमनी मेलडी माना नोमनी महामाया नोमनी मन माया लागी रे मन माया लागी रे एनी अम्मी बरिया कलड़ी हे तनी वादलड़ी अम्मी बरिया कलड़ी हे तनी वादलड़ी मन माया लागी रे मन लगनी लागी रे हे नोना रे नोन पणती ने बाला रे बाल पणती नोना मारी मेलडी माना नोमनी ए मारी मेलडी माना नोमनी लोर हजीरा रे दोमनी मन माया लागी रे मन लगनी लागी रे लागी रे मन माया लागी रे माता जी नी लगनी लागी रे माड़ी बमणू मने आपती छोरूड़ा गणी ने मारी हम बाळे तो रातती हो मारा रे अंतरनी बधी बात ये तो जानती हूँ जा अटकू त्या मां मेलडी मार्ग बतावती हाथी मारी भगती मोटी मानी शक्ति हाथी मारी भगती मेलडी माना नोमनी ए मेलडी माना नोमनी महामाया नोमनी मन माया लागी रे
लागी रे मन माया लागी रे माताजी नी लगनी लागी रे। आखड़ी थी आंसू आवे ई पहला, आखड़ी थी आंसू आवे ई पहला। माँ मेलड़ी अटक्या काम उकेल्या, पुकार मारो होठे पुगे ई पहला। मावलड़ीए आवीने हाथ माथ मेल्या, वो मेलड़ी जेनी मावड़ी तारे ये नी वेलड़ी। नसीब नी कोई दी ना डूबे नावलड़ी, मेलड़ी जेनी मावड़ी तारे ये नी वेलड़ी। नसीब नी कोई दी ना आखड़ी थी आंसू आवे ई पहला। माँ मेलड़ी अटक्या काम उकेल्या, मावलड़ी अटक्या काम उकेल्या। परचानी पुरनार रे विपत वेला मेलड़ी दौड़ी आवनार रे। तारी दया थी मां सघड़ू मार सुख छे, दुख ना तड़का मां सुख नी छाय छे। हो लेख मां मेख मारे तू नसीब हव ना बदले तू। वारे जेनी आवे वांधारी मेहर एने करती तू। लेख मां मेख मारे तू नसीब हो ना बदले तू। वारे जेनी आवे वांधारी मेहर एने करती तू। उगता पुरना तेज अम आंगणे पधार्या, मेलड़ी आवीने फाड़दंग गाम में बिराजा। आखड़ी थी आंसू आवे ई पहला। माँ मेलड़ी अटक्या काम उकेल्या, मावलड़ी अटक्या काम उकेल्या।
માવલડીએ આંખોના નીરને ઠર્યા આખડીએથી આંસુ આવે ઈ પહેલા મામે ઉતારો આરતી માં મેલડીની આરતી હે ઉતારો આરતી માં મેલડીની આરતી મેલડીની આરતી દુખડાની વારતી મેલડીની આરતી દુખડાની વારતી ઉતારો આરતી માં મેલડીની આરતી સરારે હમિયા નકટી વાવે માતાજીનું ધામ છે સરારે હમિયા નકટી વાવે માતાજીનું ધામ છે માનવીના હૈયે ઓઠે મેલડીનું નામ છે કળયુગમાં કામ એનું સંકટ નિવારતી કળયુગમાં કામ એનું સંકટ નિવારતી ઉતારો આરતી માં મેલડીની આરતી ખેડાના ખૂટવાળી મેલડી દયાળી ખેડાના ખૂટવાળી મેલડી દયાળી કડીના કાંગરે ભગતોએ ભાળી વાલાસણ વાળી માળી વિઘ્નો વિદારતી વાલાસણ વાળી માળી વિઘ્નો વિદારતી ઉતારો આરતી માં મેલડીની આરતી
મેલડી માની આરતી નટુ દાન ગાય છે મેલડી માની આરતી રે નટુ દાન ગાય છે ઘર ઘરમાં માવડીના દીવડાઓ થાય છે માડીની આરતી અંતર ઉજાળતી માડીની આરતી અંતર ઉજાળતી ઉતારો આરતી માં મેલડીની આરતી એ ઉતારો આરતી માં મેલડીની આરતી મેલડીની આરતી દુખડાની વારતી મેલડીની આરતી દુખડાની વારતી ઉતારો આરતી માં મેલડીની આરતી એ ઉતારો આરતી માં મેલડીની આરતી ઉતારો આરતી માં મેલડીની આરતી મારી મેલડી માની જળહળ જ્યોતું મંદિરે પ્રગટાવી રે કુળદેવીની જળહળ જ્યોતું મંદિરે પ્રગટાવી રે આરતીની શોભા અપાર જગમાં ગુંજે તારું નામ જય જય મેલડી માની આરતી મારી કુળદેવીની આરતી મારી મેલડી માની જળહળ જ્યોતું મંદિરે પ્રગટાવી રે